श्रीमद वाल्मीकि रामायणम सुंदर कांडम एकोन विंश सर्ग तस्वे तत काले राजपुत्री निंदता रूप वनसंपन्नं संपन्न भूषणोत्तम भूषित तथो दृष्ट वैदेह रावण राक्षसाधिपम प्रावे पतवरारोह प्रवाते कदली यथा छाद्य बाहुभ्यां च पयोदर उपविष्टा विशालाक्षी हृदति वरवर्णिनी दशग्रीवस्तु वै देहीं रक्षितां राक्षसीगणैः ददशदीनां दुःखार्तां नावं यन्नामि वार्णि वार्णवर्णवे ददश्रदीनां दुःखार्तां नावं यन्नामि वार्णवे असंवृतायामासीनां धरण्यां संशितव्रतां छिन्नां प्रपतितां भूमौ शाकामिव वनस्पतेः मलमण्डलदिग्धाङ्गीं मण्डनार्हा मण्ड मृणाली पङ्कदिग्धेज्

वेष्टमानामथाविष्टां पन्नगेन्द्र वधूमिव दूष्यमाणां ग्रहेणेव रोहिणीं

विमानितां प्रज्ञामिव परीक्षिना माषां प्रतिजहतामिव आयतिमिव विग्वस्तामाज्ञां प्रति जहतामिव दीप्तामिव दिशं काले पूजामपह हतामिव पौर्णमासीमिव निशां तमोग्रस्थेन्द्रुमण्डलां पद्मिनीमिव विध्वस्तां हत च मुमिव प्रभामिव तयोध्वस्ताम् उपक्षीनाभि वापरा वापगां वेदीमिव परामृष्टां शान्तामग्निशिकामिव उत्कृष्टपर्णकमलां वित्रासित हस्तिहस्तपरामृष्टाम् आकुलामिव पद्मिनीम् पतिशोका शुष्का नदी विस्रवितामी वरया मृजया हिना कृष्णपक्षे निशा सुकुमारीजातांगीं रत्न गर्भगृह गृहोच तप्यमानामि वोष्णेन मृणनि मृणाली मचिरो द्रुताम गृहीताम लेडिताम गृहीताम लौडिताम तं स्तम्भे तं, यूतपेन विनाकृताम निश्वसन्तीं सुदुक्कारतां गजराजवधूमिव एकया दीर्घया वेण्या शोभमानामयन्तत्मयन्मयत्नतः मैं, नीलया नीरदापाये वनराज्यमहीमिव उपवासेन शोकेन च भयेन च परीक्षीणां कृशां दीनाम् अल्पाहारां तपोदनाम् आयछमानां दुःखार्तां प्राञ्जलिं देवतामिव भावेन रघुमुख्यस्य दशग्रीवपराभवम्